युद्धपरिश्रान्तम् समरे चिन्तया स्थितम् रावणम् जाग्रतो दृष्ट्वा युद्धाय समुपस्थिताम् स्वाहा दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्य ब्रवीद्राममगस्त्यो भगवान् सदा स्वाहा राम राम महाबाहो शृणुगह्यम् सनातनम् येन सर्वा नरीन् वत्सा समरे विजयस्यसे स्वाहा आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनम् जयावहम् जपन् नित्यमक्षयम् परमम् शिवम् स्वाहा सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् स्वाहा रश्मिमन्तम् समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विभस्वन्तम् भास्करम् भुवनेश्वरम् स्वाहा सर्वदेवात्मको हे स तेजस्वी रश्मिभावनः एष देवासुरगणाल्लोकान् पाति गभस्तिभिः स्वाहा एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदत्कालो यमः सोमो यमाम्पतिः स्वाहा पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः स्वाहा आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः स्वाहा अहिरश्वसहस्रार्ची सप्तसप्तिर्मरीचिमान् त्रिमिरोन्मथनः शम्भुस्पष्टा मार्कण्डको सुमान् स्वाहा हिरण्यगर्भः शिशिरस्तपलो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः स्वाहा व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपामित्रो बिन्धवेति प्लवङ्गमः स्वाहा आतपी मण्डली मृत्यो पिङ्गल